नमो नमः। नवमकक्ष्यायाः मणिका इति अभ्यासपुस्तकस्य अनुशिक्षणे स्वागतम्। अधुना वयं षष्ठस्य अभ्यासस्य प्रथमं भागं पठामः। अभ्यासस्य नाम अस्ति वर्तमानकालः अथवा लट्लकारः। कालः अर्थात् समयः अथवा टेन्स् इति भवति। कालः त्रिप्रकारकः भवति, यथा वर्तमानकालः, भूतकालः, भविष्यत्कालः च। भवतु, प्रथमं वर्तमानकालं पश्यामः। प्रारब्धः अपरिसमाप्तः च कालः वर्तमानकालः भवति। प्रारब्धः अर्थात् यस्य आरंभः जातः अस्ति, जो आरंभ हो चुका हो। अपरिसमाप्तः अर्थात् न परिसमाप्तः, जो समाप्त न हुआ हो। उदाहरणार्थम् इदं चित्रं पश्यन्तु। छात्रः पठति अर्थात् छात्रः पठनक्रियां करोति, पढ़ने की क्रिया को करता है। अत्र पठनक्रिया आरब्धा अस्ति, परन्तु पठनक्रिया न समाप्ता अस्ति। अतः एव यस्मिन् काले एषा पठनक्रिया प्रचलति सः कालः वर्तमानकालः इति कथ्यते। एवमेव मात्रं पठनक्रिया एव न, अपितु या कापि क्रिया आरब्धा परन्तु न समाप्ता, तत्र वर्तमानकालः भवति इति अवगन्तव्यम्। इदानीम् अधोलिखितवाक्येषु यानि क्रियापदानि सन्ति तानि रेखाङ्कितानि कुर्वन्तु। उदाहरणाय अत्र वाक्यद्वयं दत्तम् अस्ति, यथा बालकः पठति, छात्राः उपविशन्ति। बालकः पठति अस्मिन् वाक्ये पठति इति पदस्य अधः एका रेखा दत्ता अस्ति। पठति अर्थात् पठनं करोति, पढ़ता है। अत्र पठति इति क्रियापदम् अस्ति। अधुना द्वितीयं वाक्यं पश्यामः। छात्राः उपविशन्ति। अत्र उपविशन्ति इति पदस्य अधः रेखा अस्ति, अतः उपविशन्ति इति क्रियापदम् अस्ति। उपविशन्ति इत्यस्य अर्थः भवति बैठते हैं अथवा बैठती हैं। एवमेव अन्येषु वाक्येषु अपि क्रियापदानां रेखाङ्कनं कुर्मः। सीता नृत्यति। अत्र नृत्यति इति क्रियापदम् अस्ति। नृत्यति अर्थात् नाचती है। मयूराः नृत्यन्ति। अत्र नृत्यन्ति इति क्रियापदम् अस्ति। नृत्यन्ति अर्थात् नाचते हैं। हंसः तरति। अत्र तरति इति क्रियापदम् अस्ति। तरति अर्थात् तैरता है। वानराः कूर्दन्ति। अत्र कूर्दन्ति इति क्रियापदम् अस्ति। कूर्दन्ति अर्थात् कूदते हैं। भवती वार्तालापं करोति। अत्र करोति इति क्रियापदम् अस्ति। करोति अर्थात् करती हैं। आवां देशं रक्षावः। अत्र रक्षावः इति क्रियापदम् अस्ति। रक्षावः अर्थात् हम दोनों रक्षा करते हैं अथवा हम दोनों रक्षा करती हैं। वयं मित्रं स्मरामः। अत्र स्मरामः इति क्रियापदम् अस्ति। स्मरामः अर्थात् स्मरण करते हैं अथवा स्मरण करती हैं। यूयं किं लिखथ। अत्र लिखथ इति क्रियापदम् अस्ति। लिखथ अर्थात् तुम सब लिखती हो अथवा तुम सब लिखते हो।
सा क्षीरं पचति। अत्र पचति इति क्रियापदम् अस्ति। पचति अर्थात् पकाती है। एवं प्रकारेण उपरि लिखितेषु वाक्येषु वयं पश्यामः यत् सर्वत्र क्रियायाः आरम्भः जातः अस्ति, परन्तु क्रियायाः समाप्तिः कुत्रापि न जाता अस्ति। अतः एव सर्वत्र वर्तमानकालः अस्ति। वर्तमानकालस्य कृते लट् लकारस्य प्रयोगः भवति। लट्, लिट्, लुट्, लृट्, लेट्, लोट्, लङ्, लिङ्, लुङ्, लृङ् इति क्रमशः 10 लकाराः सन्ति। एकस्मिन् लकारे 9 क्रियापदानि भवन्ति। धातूनां प्रत्ययैः सह मेलनेन क्रियापदानां निर्माणं भवति। धातूनां 2 पदे भवतः। परस्मैपदम् इति एकम्, आत्मनेपदम् इति च द्वितीयम्। परस्मैपदे क्रियापदानाम् अन्ते ति, तः, अन्ति इत्यादि श्रवणं भवति। आत्मनेपदे क्रियापदानाम् अन्ते ते, इते, अन्ते इत्यादि श्रवणं भवति। प्रत्येकं लकारे 3 पुरुषाः भवन्ति। अन्यपुरुषः अथवा प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः च। प्रत्येकं लकारे 3 वचनानि भवन्ति। एकवचनं, द्विवचनं, बहुवचनं च। अधुना लट् लकारस्य 9 रूपाणां विषये विस्तारपूर्वकं जानीमः। मित्राणि, अवधानेन शृण्वन्तु। लट् लकारस्य प्रथमपुरुषे कर्तृपदानि कानि भवन्ति इति पश्यामः। अत्र संज्ञापदानि अथवा सर्वनामपदानि कर्तृपदानि भवन्ति। संज्ञापदानि यथा रमा, रामः, बालकः इत्यादीनि। सर्वनामपदानि यथा सः, सा, तत् इत्यादीनि। प्रथमपुरुषे 3 वचनानि भवन्ति इति तु वयं जानीमः एव। 3 वचनेषु 3 प्रत्ययाः भवन्ति। परस्मैपदे ति इति एकवचने, तः इति द्विवचने, अन्ति इति च बहुवचने भवति। आदौ एतान् परस्मैपदप्रत्ययान् केनचित् धातुना सह योजयित्वा क्रियापदानां निर्माणं कुर्मः। पठ इति धातुः अस्ति। 3 प्रत्ययैः सह एतं योजयामः। अत्र धातुप्रत्यययोर्मध्ये कुत्रचित् अकारः अपि योजनीयः भवति। पठ, अ, ति इति मेलनेन पठति। पठ, अ, तः इति मेलनेन पठतः। पठ, अन्ति इति मेलनेन पठन्ति इति रूपाणि भवन्ति। मध्ये कुत्र अकारः योजनीयः कुत्र न इति वयम् अग्रिमासु कक्ष्यासु पठिष्यामः। अधुना एकम् एकं कर्तृपदम्, एकम् एकं च क्रियापदं स्वीकृत्य वाक्यानां निर्माणं कुर्मः। यथा रमा पठति अथवा रामः पठति अथवा बालकः पठति। एवमेव सः पठति, सा पठति इत्यादि। अत्र अवधानं भवेत् यत् कर्तृपदं यस्मिन् वचने यस्मिन् च पुरुषे भवति, क्रियापदम् अपि तस्मिन् एव वचने तस्मिन् एव च पुरुषे भवेत्। यथा अत्र सर्वाणि कर्तृपदानि एकवचने सन्ति, अतः
सर्वत्र क्रियापदानि अपि एकवचने एव सन्ति। अधुना द्विवचने कानिचन वाक्यानि पश्यन्तु। रमे पठतः अथवा रामौ पठतः अथवा बालकौ पठतः इत्यादि। एवमेव सर्वनामपदेषु अपि तौ पठतः अथवा ते पठतः इत्यादि। अत्रापि वचनव्यवस्था तथैव, अर्थात् यदि कर्तृपदानि द्विवचने सन्ति तर्हि सर्वत्र क्रियापदानि अपि द्विवचने एव सन्ति। बहुवचने यथा रमाः पठन्ति अथवा रामाः पठन्ति अथवा बालकाः पठन्ति अथवा ते पठन्ति ताः पठन्ति इत्यादि। अत्रापि सर्वत्र यदि कर्तृपदानि बहुवचने सन्ति तर्हि क्रियापदानि अपि बहुवचने एव सन्ति। एवं प्रकारेण प्रथमपुरुषस्य कर्तृपदैः सह प्रथमपुरुषस्य एव क्रियापदानां प्रयोगः कर्तव्यः भवति। अधुना परस्मैपदे एव मध्यमपुरुषस्य व्यवस्थां पश्यामः। अत्र त्वं, युवां, यूयम् इति एतानि कर्तृपदानि भवन्ति। एतानि क्रमशः एकवचने, द्विवचने, बहुवचने च सन्ति। मध्यमपुरुषे अपि त्रीणि वचनानि भवन्ति। अत्रापि त्रिषु वचनेषु त्रयः प्रत्ययाः भवन्ति। सि इति एकवचने, थः इति द्विवचने, थ इति च बहुवचने भवति। एतान् प्रत्ययान् अपि पठधातुना सह योजयित्वा क्रियापदानां निर्माणं कुर्मः। अत्र धातुप्रत्यययोर्मध्ये कुत्रचित् अकारः अपि योजनीयः भवति। पठ, अ, सि इति मेलनेन पठसि। पठ, अ, थः इति मेलनेन पठथः। पठ, अ, थ इति च मेलनेन पठथ इति रूपाणि भवन्ति। अधुना एकम् एकं कर्तृपदम्, एकम् एकं च क्रियापदं स्वीकृत्य वाक्यानां निर्माणं कुर्मः। यथा त्वं पठसि। अत्रापि वयं पश्यामः यत् कर्तृपदं त्वम् इति एकवचने अस्ति। अतः पठसि इति क्रियापदम् अपि एकवचने एव अस्ति। त्वं पठसि अर्थात् तुम पढ़ते हो अथवा तुम पढ़ती हो। अधुना द्विवचनं पश्यन्तु। युवां पठथः इति। तुम दोनों पढ़ते हो अथवा तुम दोनों पढ़ती हो। युवाम् इति द्विवचने अस्ति, अतः पठथः इति क्रियापदम् अपि द्विवचने अस्ति। बहुवचने यथा यूयं पठथ इति, तुम सब पढ़ते हो अथवा तुम सब पढ़ती हो। यूयम् इति बहुवचने अस्ति, अतः पठथ इति क्रियापदम् अपि बहुवचने अस्ति। अधुना परस्मैपदस्य उत्तमपुरुषस्य व्यवस्थां पश्यामः। अत्र अहम्, आवां, वयम् इति एतानि कर्तृपदानि भवन्ति। एतानि क्रमशः एकवचने, द्विवचने, बहुवचने च सन्ति। उत्तमपुरुषे अपि त्रीणि वचनानि भवन्ति। अत्रापि त्रिषु वचनेषु त्रयः प्रत्ययाः भवन्ति। मि इति एकवचने, वः इति द्विवचने, मः इति च बहुवचने भवति।
एतान् प्रत्ययान् अपि पठधातुना सह योजयित्वा क्रियापदानां निर्माणं कुर्मः। अत्र धातुप्रत्यययोर्मध्ये कुत्रचित् आकारः अपि योजनीयः भवति। पठ आमि इति मेलनेन पठामि, पठ आवः इति मेलनेन पठावः, पठ आमः इति च मेलनेन पठामः इति रूपाणि भवन्ति। अधुना एकम् एकं कर्तृपदम् एकम् एकं च क्रियापदं स्वीकृत्य वाक्यानां निर्माणं कुर्मः। यथा अहं पठामि। अत्रापि वयं पश्यामः यत् कर्तृपदम् अहम् इति एकवचने अस्ति, अतः पठामि इति क्रियापदम् अपि एकवचने एव अस्ति। अहं पठामि अर्थात मैं पढ़ता हूं अथवा मैं पढ़ती हूं। अधुना द्विवचनं पश्यन्तु। आवां पठावः इति, हम दोनों पढ़ते हैं। आवाम इति द्विवचने अस्ति, अतः पठावः इति क्रियापदम् अपि द्विवचने अस्ति। बहुवचने यथा वयं पठामः इति, हम सब पढ़ते हैं, वयम् इति बहुवचने अस्ति, अतः पठामः इति क्रियापदम् अपि बहुवचने अस्ति। इतोपि एकवारं परस्मैपदरूपाणि ध्यानेन शृण्वन्तु। पठति, पठतः, पठन्ति, पठसि, पठथः, पठथ, पठामि, पठावः, पठामः इति। एतानि आसन् परस्मैपदस्य नवरूपाणि। अधुना आत्मनेपदे लट्लकारस्य नवरूपाणां विषये विस्तारपूर्वकं जानीमः। मित्राणि, अवधानेन शृण्वन्तु। आत्मनेपदे अपि संज्ञापदानि अथवा सर्वनामपदानि कर्तृपदानि भवन्ति। संज्ञापदानि यथा मीरा, निर्धनः, बालकः इत्यादीनि। सर्वनामपदानि यथा सः, सा, तत् इत्यादीनि। अत्रापि प्रथमपुरुषे त्रीणि वचनानि भवन्ति। त्रिषु वचनेषु त्रयः प्रत्ययाः भवन्ति। ते इति एकवचने, इते इति द्विवचने, अन्ते इति च बहुवचने भवति। इदानीम् एतान् आत्मनेपदप्रत्ययान् केनचित् धातुना सह योजयित्वा क्रियापदानां निर्माणं कुर्मः। लभ इति धातुः अस्ति। त्रिभिः प्रत्ययैः सह एतं योजयामः। लभते इति मेलनेन लभते इति भवति। लभ इते इति मेलनेन लभेते इति भवति। लभेते इति मेलनेन कथं जातम्? वक्तुं शक्नुवन्ति वा? स्मरन्ति वा गुणसन्धिम्? समीचीनम्। अकारस्य इकारस्य च मेलनेन अत्र ए इति गुणः जातः अस्ति, अतः लभेते इति भवति। लभ अन्ते इति मेलनेन लभन्ते इति रूपाणि भवन्ति। अधुना एकम् एकं कर्तृपदम् एकम् एकं च क्रियापदं स्वीकृत्य वाक्यानां निर्माणं कुर्मः। यथा मीरा कृष्णं लभते, अथवा निर्धनः धनं लभते, अथवा बालकः मोदकं लभते। एवमेव सः लभते, सा लभते इत्यादि। आत्मनेपदे अपि कर्तृपदं यस्मिन् वचने भवति, क्रियापदम् अपि तस्मिन् एव वचने भवेत्। यथा अत्र सर्वाणि कर्तृपदानि
एकवचने सन्ति, अतः क्रियापदम् अपि एकवचने एव अस्ति। अधुना द्विवचने कानिचन वाक्यानि पश्यन्तु। निर्धनौ धनं लभेते अथवा बालकौ मोदकं लभेते इत्यादि। एवमेव सर्वनामपदेषु अपि तौ लभेते अथवा ते लभेते इत्यादि। अत्रापि वचनव्यवस्था तथैव, अर्थात् यदि कर्तृपदं द्विवचने अस्ति तर्हि सर्वत्र क्रियापदम् अपि द्विवचने एव अस्ति। बहुवचने यथा निर्धनाः धनं लभन्ते अथवा बालकाः मोदकं लभन्ते अथवा ते लभन्ते, ताः लभन्ते इत्यादि। अत्रापि सर्वत्र यदि कर्तृपदानि बहुवचने सन्ति तर्हि क्रियापदानि अपि बहुवचने एव सन्ति। एवं प्रकारेण आत्मनेपदे अपि प्रथमपुरुषस्य कर्तृपदैः सह प्रथमपुरुषस्य एव क्रियापदानां प्रयोगः कर्तव्यः भवति। अधुना आत्मनेपदे मध्यमपुरुषस्य व्यवस्थां पश्यामः। अत्रापि त्वं, युवां, यूयम् इति एतानि एव कर्तृपदानि भवन्ति। एतानि क्रमशः एकवचने, द्विवचने, बहुवचने च सन्ति। मध्यमपुरुषे अपि त्रीणि वचनानि भवन्ति। अत्रापि त्रिषु वचनेषु त्रयः प्रत्ययाः भवन्ति। से इति एकवचने, इथे इति द्विवचने, द्वे इति च बहुवचने भवति। एतान् प्रत्ययान् अपि लभधातुना सह योजयित्वा क्रियापदानां निर्माणं कुर्मः। लभ से इति मेलनेन लभसे, लभ इथे इति मेलनेन लभेथे, लभ द्वे इति च मेलनेन लभध्वे इति रूपाणि भवन्ति। अधुना एकम् एकं कर्तृपदम्, एकम् एकं च क्रियापदं स्वीकृत्य वाक्यानां निर्माणं कुर्मः। यथा त्वं पुण्यं लभसे। अत्रापि वयं पश्यामः यत् कर्तृपदं त्वम् इति एकवचने अस्ति, अतः लभसे इति क्रियापदम् अपि एकवचने एव अस्ति। त्वं पुण्यं लभसे अर्थात तुम पुण्य को प्राप्त करते हो। अधुना द्विवचनं पश्यन्तु। युवां पुण्यं लभेथे इति। तुम दोनों पुण्य को प्राप्त करते हो। युवाम इति द्विवचने अस्ति, अतः लभेथे इति क्रियापदम् अपि द्विवचने अस्ति। बहुवचने यथा यूयं पुण्यं लभध्वे इति। तुम सब पुण्य को प्राप्त करते हो। यूयम इति बहुवचने अस्ति, अतः लभध्वे इति क्रियापदम् अपि बहुवचने अस्ति। अधुना आत्मनेपदस्य उत्तमपुरुषस्य व्यवस्थां पश्यामः। अत्र अहम्, आवां, वयम् इति एतानि कर्तृपदानि भवन्ति। एतानि क्रमशः एकवचने, द्विवचने, बहुवचने च सन्ति। उत्तमपुरुषे अपि त्रीणि वचनानि भवन्ति। अत्रापि त्रिषु वचनेषु त्रयः प्रत्ययाः भवन्ति। इ इति एकवचने, वहे इति द्विवचने, महे इति च बहुवचने भवति। एतान् प्रत्ययान् अपि लभधातुना सह योजयित्वा क्रियापदानां निर्माणं कुर्मः। लभ इति मेलनेन लभे इति भवति। द्विवचने बहुवचने च धातु प्रत्यययोर्मध्ये
कुत्रचित् आकारः अपि योजनीयः भवति। लभ आ वहे इति मेलनेन लभावहे, लभ आ महे इति च मेलनेन लभामहे इति रूपाणि भवन्ति। अधुना एकम् एकं कर्तृपदम् एकम् एकं च क्रियापदं स्वीकृत्य वाक्यानां निर्माणं कुर्मः। यथा अहं पुरस्कारं लभे। अत्रापि वयं पश्यामः यत् कर्तृपदम् अहम् इति एकवचने अस्ति। अतः लभे इति क्रियापदम् अपि एकवचने एव अस्ति। अहं लभे अर्थात मैं प्राप्त करता हूं। अधुना द्विवचनं पश्यन्तु। आवां पुरस्कारं लभावहे इति। हम दोनों पुरस्कार प्राप्त करते हैं। आवाम इति द्विवचने अस्ति, अतः लभावहे इति क्रियापदम् अपि द्विवचने अस्ति। बहुवचने यथा वयं पुरस्कारं लभामहे इति, हम सब पुरस्कार प्राप्त करते हैं। वयम् इति बहुवचने अस्ति, अतः लभामहे इति क्रियापदम् अपि बहुवचने अस्ति। इतोपि एकवारम् आत्मनेपदस्य रूपाणि ध्यानेन शृण्वन्तु। लभते, लभेते, लभन्ते, लभसे, लभेथे, लभध्वे, लभे, लभावहे, लभामहे इति। मित्राणि, अत्र तु उदाहरणार्थं पठ लभ इति द्वयोः एव धात्वोः प्रयोगः कृतः अस्ति। एतादृशाः 2,000,000 धातवः सन्ति। तैः धातुभिः सह अपि एतान् प्रत्ययान् योजयित्वा बहूनां रूपाणां निर्माणं वयं कर्तुं शक्नुमः। अधुना कर्तृपदानां समुचितक्रियापदैः सह मेलनं कुर्मः। प्रथमं कर्तृपदम् अस्ति गावः इति। एतत् कर्तृपदं कस्मिन् पुरुषे कस्मिन् वचने च अस्ति? समीचीनम्, प्रथमपुरुषे बहुवचने च अस्ति। अतः तादृशस्य क्रियापदस्य एव एतेन सह प्रयोगः कर्तव्यः यत् प्रथमपुरुषे बहुवचने च भवति। ख-स्तम्भे वयं पश्यामः यत् यच्छन्ति इति क्रियापदं प्रथमपुरुषे बहुवचने च अस्ति। मेलनेन गावः दुग्धं यच्छन्ति इति वाक्यं भवति। यच्छन्ति अर्थात देती हैं। अत्र एकवचने यच्छति, द्विवचने च यच्छतः इति रूपं भवति। हरिणाः इति द्वितीयं कर्तृपदम् अस्ति। अत्र हरिणाः इति कर्तृपदं प्रथमपुरुषे बहुवचने अस्ति। भ्रमन्ति इति क्रियापदम् अपि प्रथमपुरुषे बहुवचने एव अस्ति। भ्रमन्ति अर्थात भ्रमण करते हैं। हरिणाः इतस्ततः वृथा भ्रमन्ति इति वाक्यं भवति। अत्र एकवचने भ्रमति, द्विवचने च भ्रमतः इति रूपं भवति। अग्रिमं कर्तृपदं वृक्षाः इति प्रथमपुरुषे बहुवचने च अस्ति। अत्रापि यच्छन्ति इति क्रियापदस्य प्रयोगं कुर्मः। मेलनेन वृक्षाः प्राणवायुं यच्छन्ति इति वाक्यं भवति। अग्रिमं कर्तृपदं स्त्रीलिङ्गे अस्ति। ते इति। एतत् कर्तृपदं
प्रथमपुरुषे द्विवचने च अस्ति। ख-स्तम्भे वयं पश्यामः यत् कुरुतः इति एकम् एव क्रियापदं प्रथमपुरुषे द्विवचने च अस्ति। मेलनेन ते परहितं कुरुतः इति वाक्यं भवति। कुरुतः अर्थात् वे दोनों करती हैं। तानि मित्राणि इति अग्रिमं कर्तृपदद्वयम् अस्ति। तानि इति पदं मित्राणि इति पदस्य सर्वनामविशेषणं भवति। अत्र तानि मित्राणि इति कर्तृपदद्वयं प्रथमपुरुषे बहुवचने अस्ति। शृण्वन्ति इति क्रियापदम् अपि प्रथमपुरुषे बहुवचने एव अस्ति। शृण्वन्ति अर्थात् सुनते हैं। तानि मित्राणि गीतं शृण्वन्ति इति वाक्यं भवति। अत्र एकवचने शृणोति, द्विवचने च शृणुतः इति रूपं भवति। अग्रिमं कर्तृपदम् अहम् इति उत्तमपुरुषे एकवचने च अस्ति। अत्र क्रीडामि इति क्रियापदस्य प्रयोगं कुर्मः। मेलनेन अहं कन्दुकेन क्रीडामि इति वाक्यं भवति। अत्र द्विवचने क्रीडावः, बहुवचने च क्रीडामः इति रूपं भवति। वयम् इति अग्रिमं कर्तृपदम् अस्ति। उत्तमपुरुषे बहुवचने च अस्ति एतत्। अतः बहुवचनस्य एव क्रियापदम् अपेक्षितम्। स्मरामः इति क्रियापदस्य प्रयोगं कुर्मः। वयम् ईश्वरं स्मरामः इति वाक्यं भवति। स्मरामि इति एकवचने, स्मरावः इति च द्विवचने भवति। त्वम् इति अग्रिमं कर्तृपदम् अस्ति। अत्र त्वम् इति कर्तृपदं मध्यमपुरुषे एकवचने अस्ति। खेलसि इति क्रियापदम् अपि मध्यमपुरुषे एकवचने एव अस्ति। त्वं क्रिकेट् खेलं खेलसि इति वाक्यं भवति। अत्र द्विवचने खेलथः, बहुवचने च खेलथ इति रूपं भवति। अग्रिमं कर्तृपदं युवाम् इति मध्यमपुरुषे द्विवचने च अस्ति। अत्र परिचरथः इति क्रियापदस्य प्रयोगं कुर्मः। मेलनेन युवां रुग्णान् परिचरथः इति वाक्यं भवति। परिचरथः अर्थात् सेवां कुरुतः। अत्र एकवचने परिचरसि, बहुवचने च परिचरथ इति रूपं भवति। भवन्तः इति अग्रिमं कर्तृपदम् अस्ति। प्रथमपुरुषे बहुवचने च अस्ति एतत्। अतः बहुवचनस्य एव क्रियापदम् अपेक्षितम्। कुर्वन्ति इति क्रियापदस्य प्रयोगं कुर्मः। भवन्तः किं वार्तालापं कुर्वन्ति इति वाक्यं भवति। करोति इति एकवचने, कुरुतः इति च द्विवचने भवति। सुहृदः, एवं प्रकारेण विभिन्नैः कर्तृपदैः सह विभिन्नानां क्रियापदानां निर्माणं वयं कर्तुं शक्नुमः। तदर्थम् अधिकाधिकं क्रियापदानां विषये ज्ञातव्यम्। अस्मिन् भागे लट्लकारस्य विषये किञ्चित् वयं ज्ञातवन्तः। अग्रिमेषु भागेषु इतोपि ज्ञातव्यम् अस्ति। षष्ठस्य अभ्यासस्य प्रथमः भागः अत्र
समाप्तः भवति। मिलामः अग्रिमे भागे। धन्यवादः।